కోరిక ఇమీడియట్గా మాట్లాడుతున్నామా ఎమ్మెల్యే వారంలో కమ్మ మాది ఇమీడియట్గా మాట్లాడుతున్నా ఉండరు రైట్ ఓకే సార్ नूतन गंगा देवी देवतानुग्रह प्रसाद सिद्धिकाल सर्वं कार्यानुकूल सिद्धिकाल वैवस्वन्मन्त्रे कलियुगे पादजम्बोर्गे भारतवर्षे भारतखण्डे मेरोः दक्षिणे भागे शाली वामसकाब्दे बौद्धवतारे अस्मिन् पुण्यक्षेत्रे पुण्यमोस्तुते दीपेन हरते पापं भुजादि नमोस्तुते विधिमन्त्रेण स्याः सर्वान् कार्यानुकूल सिद्धिकाल गंगा ओम भूमकेतने नमः ओम गणाधीशाय नमः ओम पालचन्द्राय नमः ओम गजाननाय नमः हेरम्बाय नमः ओम मूषिकवाहनाय नमः ओम मोदकहस्ताय नमः ओम चामरकर्णाय नमः ओम विलम्बितसूत्राय नमः ओम वामनरूपाय नमः ओम ईश्वरपुत्राय नमः ओम सिद्धिविनायकाय नमः धूपं सुगन्धं शुभ्रोहर कपिलाय संयुक्तं धूपोढं प्रतिष्ठितं धूपमाग्रापयामि साजनकृतसंयुक्तमधिकाय वरिष्ठं मया गृहाणमङ्गलं दीपं त्रैलोक्यं तिमिरापः दीपः तत्सर्वण्यं भर्गो देवस्य धीमहि जीयोयामि हिरण्यवर्णाय नमः सुवर्णवर्णपुष्पाणि दक्षिणान् समर्पयामि स्नपयामि स्नानं वां हिरण्यमात्रं मतो पूर्णं ददाति मधुर्योसानि चेत् एकदा ब्रह्मणा उपहरति एकदैवाय जमानो आयुस्तेजो ददाति सुलग्नो सावधानो शुभमुहूर्तो सावधानो श्रीलक्ष्मीनारायण ध्यान सावधान कर्पूर उत्तर नीराञ्जनं धरिष्यामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनशन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माणां पापात्मा पापशम्भव त्राहि मां कृपया देवा शरणागतवत्सल अन्यदा शरणं नास्ति त्वमेवं शरणं मम तस्कुर्भावेन रक्ष रक्ष गंगा देवी देवता वरप्रसाद सुप्रीतो सप्रसन्ना वरदा भ्रवन्तु